शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। वागर्थाविमुक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वन्यवृत्तिरिमां शश्वदात्मानुगमनेन गाम् वन्यवृत्तिरिमां शश्वदात्मानुगमनेन गाम् वन्यवृत्तिरिमां शश्वदात्मानुगमनेन गाम् विद्याम् अभ्यसनेनेव प्रसादयितुमर्हसि। विद्यामभ्यसनेनेव प्रसादयितुमर्हसि विद्यामभ्यसनेनेव प्रसादयितुमर्हसि वन्यवृत्तिः हम्म, इमां हम्म। शश्वत् आत्मानुगम अनेन गाम् आत्मानुगमनेन। आत्मानुगमनेन हम्म, गाम् विद्याम् अभ्यसनेन एव हम्म, प्रसादयितुम् अर्हसि हम्म, अर्हसि हम्म, प्रसादयितुम् अर्हसि हम्म। आम्, केन? आ, केन आम्, आत्मानुगमनेन काम् आत्मानुगमनेन? काम् आत्मानुगमनेन गाम् आत्मानुगमनेन हम्म, आ, गाम् हम्म, कीदृशी हम्म। अ, इमाम् इमाम् इमां इमाम् गाम् आम्, आत्मानुगमनेन शश्वदात्मानुगमनेन। अश्- कः कथं भूतः सन्? आम्, वन्यवृत्तिः वन्यवृत्तिः सन् इमां गां शश्वदात्मानुगमनेन प्रसादयितुम् अर्हसि। केन इव? येनैव विद्याम् अभ्यसनेन एव इव इव अभ्यसनेन इव कामभ्यसनेन इव। अभ्यसनेन विद्याम् अभ्यसनेन इव तर्हि वन्यवृत्तिः सन् इमां गां शश्वदात्मानुगमनेन विद्याम् अभ्यसनेन इव प्रसादयितुम् अर्हसि। वन्यवृत्तिः सन् इमां गां शश्वतात्मानुगमनेन हम्म, विद्याम् अभ्यसनेन इव प्रसादयितुम् अर्हसि हम्म, हम्म, आ, हम्म। तर्हि अत्र किमुच्यते? वन्यवृत्तिः। वन्यवृत्तिः नाम किम् इत्युक्तौ वृत्तिः नाम वृत्तिः नाम आहारः इत्यप्यर्थः। वृत्तिः नाम हम्म, अपाहारः। हम्म, वन्यवृत्तिः वन्यं नाम किं? वने भवं वन्यं। हाँ, यद् वने उपलभ्यते कन्दमूलादिकं तत् तदेव आहारः यस्य। नाम कन्दमूलादिकं वन्यं यदस्ति वस्तु तत् उपभुज्यमानः सन् सोऽपि एकः नियमः। कन्दमूलादिकम् इत्युक्ते கந்தமூலம்னா அப்படி ரூட்ஸ். ஸோ லைக் சிமிலர் டு ஸ்வீட் பொட்டேட்டோ. हाँ, அப்புறமா கந்தா அப்படின்னு கேரட். கேரட் இஸ் அ ஹைலி எக்ஸாட்டிக் இது vegetable வெஜிடபிள். ஸோ हाँ, நார்மலி இன் அவர் இந்தியன் ஃபாரஸ்ட் வி ஹாவ் சர்டன் ரூட்ஸ். हम्म, லைக் இந்த சாபுதானா தெரியுமா உனக்கு? हम्म, हम्म, சாபுதானா இஸ் ஆல்சோ மேட் அவுட் ஆஃப் அ ரூட். யூ நோ தட் இட்ஸ் மேட் அவுட் ओके ஆஃப் அ ரூட். ஸோ ओके அண்ட் யூ ஹாவ் சம்திங் கால்ட் அஸ் கந்த கந்தை அப்படின்னு சொல்லுவாங்க. ஸோ இட் வில் பி லைக் அ பம்ப்கின், பிளாக் கலர் பம்ப்கின் மாதிரி இருக்கும். ஸோ யூ மேக் हम्म, ஈவன் கூட் வித் தட் ஆல்சோ. ओके குழம்பு கூட் எல்லாமே பண்ணுவாங்க. ओके So there are different kinds of, I think one of the roots is called topicana. So there are हम्म, many roots. Some are sweet, some are very, what you call, sour, some are neutral. So there are many roots that are found in forests. हम्म, So therefore, it is not like going to these days trekking, hiking, where you हम्म, have full of food with you, हम्म, carry, go there, sit, and eat exotic fruits and etc. हम्म, அப்படி இல்ல. So you don't carry any food with you. हम्म,
So you eat whatever is available. यद्यत् तत्र उपलभ्यते वने तद् तद् उपभुज्यते यदा यदा जलम् उपलभ्यते तदा जलं पीयते. mm, So that is also one kind of a vrata. mm. Hmm. Hmm. Yes. तर्हि तथा भूत्वा वन्यवृत्तिः सन् भवान् इमां गाम् इयं या गौः अस्ति Mm. तस्याः तां गां शश्वत् नाम सर्वदा. Uh, शश्वत् नाम सर्वदा. well, आत्मानुगमनेन आत्मा नाम योर सेल्फ. uh, आत्म अनुगमनेन अनुगमनं नाम किं फॉलोइंग. follow. अनुगमनम् अनुपश्चात् गमनं. राइट. Uh, तव गमनेन तव अनुसरणेन mm, तां प्रसादयितुम् अर्हसि. गां प्रसादयितुम् अर्हसि. mm. नाम गां प्रसादयितुम् अर्हसि. सो यू कैन प्लीज द कौ. Uh, गाम् आत्मानुगमनेन इत्यपेक्षया आत्मानुगमनेन गां uh, प्रसादयितुम् अर्हसि. कथम्? अभ्यसनेन विद्यां यथा वा प्रसादयितुम् अर्हसि तद्वत्. नाम विद्यायाः प्रसन्नः नाम किम्? विद्या इस् uh, चेतनपदार्थ अकार्डिङ्ग्लि uh, रैट्. uh, तस्य प्रसन्नता नाम किम्? um, when uh, when at when we இப்போ ஒரு டெக்ஸ்ட் இருக்குன்னா அதை நம்ம படிச்சா அதுக்கு ஒரு இது லைக் இட் ஆட்ஸ் வேல்யூ டு. So vidyanradhyam, so vidya is also for us a deity, right? ம் So it's like a deity. ம் If you don't understand what you do, you repeat, you study ம் again. ம் So when the vidya is pleased, you will understand. ம் ம் Indida. ம் So विद्यायाः प्रसादः नाम किम् इत्युक्तौ विद्यायाः अवगमः. यदा अपेक्षते तदा सा विद्या स्फुरेत्. When you need the vidya, wisdom, it should even come to your mind. ம் Okay? इदं सर्वं कथं सिद्ध्यति? अभ्यसनेन सिद्ध्यति. अभ्यास नाम पुनः पुनः पठनेन ம் पुनः पुनः चिन्तनेन. ம் तर्हि अभ्यासेन यथा वा विद्यायाः प्रसादः प्रसन्नता भवति तद्वत् तव अनुगमनेन इयं गौः अपि प्रसन्ना भवेत्. ம் तद्वत् इमां गां प्रसादयितुं भवान् अर्हसि. ம் पुरिञ्चितो? वन्यवृत्तिः इकारान्त पुंलिङ्ग वन्यवृत्तिशब्दस्य One second. Chinmay is having some question. आत्मानुगमनम्. आत्मानुगमनं नाम आत्मा नाम तव इत्यस्मिन् अर्थे. आत्मा आत्मशब्देन प्रकृते दिलीपः अर्थः. तव अनुगमनेन अनुगमनं नाम तस्य अनुसरणं. सा यत्र तत् कथमिति अग्रे उच्यते. तद् अग्रिमश्लोके तत् आत्मानुगमनं कथमिति अग्रे उच्यते. इकारान्त पुंलिङ्ग वन्यवृत्तिशब्दस्य प्रथमाविभक्ति एकवचनान्तं रूपम् इमां दकारान्त स्त्रीलिङ्ग इयम् इदं मकारान्तः न मकारान्त स्त्रीलिङ्ग इदं शब्दस्य मकारान्त स्त्रीलिङ्ग इदं शब्दस्य द्वितीयाविभक्ति एकवचनान्तं रूपं शश्वत् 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 प्रायः इदं I will see once शश्वत्. आत्मानुगमनेन अकारान्त नपुंसकलिङ्ग आत्मानुगमनशब्दस्य तृतीयाविभक्ति एकवचनान्तं रूपं गाम् औकारान्त अत्र स्त्रीलिङ्गः स्त्रीलिङ्ग गो शब्दः पुंलिङ्गे स्त्रीलिङ्गे समानरूपं. केवलम् अर्थे भेदः. यदि पुंलिङ्गे गौः इत्युक्तौ वृषभः, स्त्रीलिङ्गे गौरित्युक्तौ धेनुः. औकारान्त स्त्रीलिङ्ग गौशब्दस्य द्वितीयाविभक्ति एकवचनान्तं रूपं विद्याम् आकारान्त स्त्रीलिङ्ग विद्याशब्दस्य द्वितीयाविभक्ति एकवचनान्तं रूपम् अभ्यसनेन अकारान्त नपुंसकलिङ्ग अभ्यसनशब्दस्य
तृतीयाविभक्ति एकवचनान्तं रूपम् इव अव्ययपदं प्रसादयितुं मुन्नन्तम् अव्ययम्। मुन् प्रत्यान्तम् अव्ययपदम् अर्हसि अर्हधातु अर्हत् पूजायाम्। अर्हत् पूजायां धातोः प्रथमपुरुष घटी मध्यम मध्यमपुरुष एकवचनान्त। लटि मध्यमपुरुषे एकवचनान्तं रूपम् वन्यवृत्तिः। वन्यवृत्तिः वन् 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 वने भवं वन्यम्। वने भवं वन्यं वन्यं वृत्तिः नाम कः आहारः। वन्यं वृत्तिः यस्य सः वन्यवृत्तिः। वृत्तिः So one who is having only food which is vanya. Hmm. आत्मानुगमनेन। आत्मानुगमनेन आत् आत्मानं अनुगमनं नाम किम्? अनुसरणम्। अनुसरणम् आत्मनः अनुगमनम्। आत्मनः अनुगमनम् आत्मानुगमनं तेन आत्मानुगमनेन जी अनुगमनं के ஏதாவது अनुपश्चात् गच्छति अनुपश्चात् गच्छति इत्यनुगमनम्। श्लोक। वन्य वन्यवृत्तिरिमां शश्वदात्मानुगमनेन गां विद्यामभ्यसनेनेव प्रसादयितुमर्हसि स्थितायां प्रतिष्ठेथाः स्थितायां स्थितिमाचरेः। प्रस्थितायां प्रतिष्ठेथाः स्थितायां स्थितिमाचरेः प्रस्थितायां प्रतिष्ठेथाः स्थितायां स्थितिमाचरेः निषण्णायां निशीदास्यां पीताम्भसि पिबेरपः। निषण्णायां निशीदास्यां पीताम्भसि पिबेरपः निषण्णायां निशीदास्यां पीताम्भसि पिबेरपः प्रस्थितायां प्रतिष्ठेथाः स्थितायां स्थितिम् आचरेः निषण्णायां निशीदास्यां निषीद निशीद अस्याम् अस्यां अस्यां पीताम्भसि पिबेरपः पिबेः अपः। पिबेः अपः There are four. प्रतिष्ठेथाः आचरेः निषीद पिबेः। पिबेः। पिबेः काः पिबेः? काः पिबेः अपः पिबेः कस्यां सत्यां? कस्यां सत्यां अस्यां सत्यां अस्यां पीताम्भसि सत्याम् एव। अस्यां पीताम्भसि सत्यां अपः पिबेः पिबेः। निषीद। निषीद सत्यां निषीद। कस्यां सत्यां? निषण्णायां सत्यां निषीद। आचरेः। कामाचरेः? स्थितिम् आचरेः सत्यां सत्यां स्थितायां सत्याम्। तायां एवमेव प्रतिष्ठायां प्रस्थितायां प्रतिष्ठेथाः। तर्हि कथं गोः अनुसरणं कथं कर्तव्यं प्रश्नः आसीत्। तर्हि एवं रूपेण इति कर्तव्यता। हौ टु डू दट् अनुगमनं? प्रस्थितायां प्रतिष्ठेथाः। इयं यदा स्थिता भवति, प्रस्थितायां नाम स्थिता भवति, तदा प्रतिष्ठेथाः। सो यू किं न न प्रस्थितायाम् इत्यस्य वेन् शी स्टार्ट्स् लीविङ्ग् देन् प्रतिष्ठेताः यू आल्सो लीव्। स्थितायां स्थितिमाचरेः वेन् शी स्टाप्स् वाकिङ्ग् यू आल्सो स्टाप्। निषण्णायां निषीदस्याः वेन् शी सिट्स् डौन् उपविष्टा सति भवान् अपि उपविशतु।
यदि सा पीताम्भसि भवति, हम्म, पीताम्भसि नाम किं? शी हू, नाम अत्र बहुव्रीहिरस्ति। हम्म, अम्भः नाम किम्? अम्भः नाम जलम्। हम्म, पीतम् अम्भः यया, यदा सा पीताम्भः अस्ति, नाम हम्म, यदा सः जलं पिबति, हम्म, तदा त्वमपि अपः पिब। हम्म, So whatever she does, you do. हम्म, That is how you have to do the Anugamana. हम्म। It's very hard, you know. Epad, you can have this as an assignment in Gurukulam. One day, one day workshop on Gavanugamanam, అనుకో. yeah? On the principles from Raghuvamshas. திலீபா இந்த மாதிரி ஒரு வருத்தம் நடிச்சுட்டு இருக்கா, அது எப்படி இருக்கும் பார்க்கலாம் அப்படின்னு அட்லீஸ்ட் ஒரு 2 hours, 2 to 3 hours. ஆனா குருகுலம்ல நாங்க தான் தண்ணி கொடுப்போம், நாங்க தான் சாப்பாடு கொடுப்போம். நாங்க எப்ப இல்ல கொடுப்போமா? விட்டுறணும். You அப்படி. have to leave the ஆமா, cows. ஆமா, ஆமா. And the 2 to 3 hours you have to leave the cows, and whatever the cow does, you have to do it. It will be fun, right? For 2 to 3 hours, it will be fun for kids. ஆமா. Hmm. Hmm. प्रस्थितायाम् Hmm. आकारान्त स्त्रीलिंग प्रस्थिता शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं Hmm. प्रतिष्ठेथाः इदम् ष्ठाधातुः प्रतीति प्रति उपसर्गपूर्वक ष्ठाधातोः विधि लिटि विधिलिट् विधिलिङ् विधिलिंग विधि मध्यमपुरुष एकवचनान्तम्। मध्यम पुरुष Hmm. मध्यम. तिष्ठेथाः आत्मनेपदे आगच्छति। ओके. हाँ. तिष्ठेत तिष्ठेयातां तिष्ठेरन् तिष्ठेथाः तिष्ठेय। न न, विधि विधौ विधौ विधि आज्ञा इति नास्ति, अत्र विधिवदपि अग्रे लोट्, विध्यर्थे लोट्, हम्म. निषीद इत्यादिकम्। स्थितायाम्। हाँ. आकारान्त स्त्रीलिंग स्थिता शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं हम्म। स्थितिम् इकारान्त स्त्रीलिंग स्थिति शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् आचरेः चरधातु आम् धातोः इत्युपसर्गपूर्वक चरधातोः विधिलिङ्गे मध्यमपुरुष एकवचनान्। निषण्णायाम् हम्म। आकारान्त स्त्रीलिंग निषण्णा शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं हम्म। निषीद हम्म। अ, अ, सदृ विशरणगत्यवसादनेषु, नी इत्युपसर्गपूर्वक सदृ विशरणगत्यवसादनेषु इति धातोः लोटि मध्यमपुरुषे एकवचनार्थम्। हम्म। अस्याम् हम्म। अ, दकारान्त स्त्रीलिंग यच्छब्दस्य वै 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 अस्याम् अ, इदं शब्दस्य इदं शब्दस्य तर्हि मकारान्त मकारान्त। मकारान्त स्त्रीलिंग इदं शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं पीताम्भसि हम्म। अ, पीताम्भसि प्रकारान्त स्त्रीलिङ्ग पीताम्भः शब्दस्य षकारान्त स्त्रीलिंग पीताम्भः शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं पिबेः पिब धातोः धातोः किं विधिलिङ् विधिलिङ्गे मध्यमपुरुष एकवचनान्तं रूपम् अपः अप अ, सकारान्त नित्यबहुवचनान्तम्। पकारान्तः आपः अपः अद्भिः अद्भ्यः अद्भ्यः अपाम् अप्सु। पकारान्त स्त्रीलिङ्ग अप्शब्दस्य द्वितीया विभक्ति बहुवचनान्तम्। अत्र पीताम्भसि इत्यस्ति, पीतम् अम्भः यया सा पीताम्भाः तस्यां पीताम्भसि। बहुव्रीहि। एकवारम्। प्रस्थितायां प्रतिष्ठेथा स्थितायां स्थितिमाचरेः निषण्णायां निषीदास्यां हाँ, निषीदास्यां क्या? पीतां पिबेरपः